कविष्यमुक्तकः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् आर्तानामार्तिहन्तारं भीतानां भीतिनाशनं द्वेषतां कालदण्डं तं रामचन्द्रं नमाम्यहम् अग्रतः पृष्ठतश्चैव पार्श्वतश्च महाबलो आकर्णपूर्णधन्वानो रक्षिता रामलक्ष्मणो सन्नदा कवची खड्गी चापबाणधरो युवा गच्छन्नममाग्रतो नित्यं रामः पातु स लक्ष्मणः नमः कोदण्डहस्ताय सन्निधिकृतशराय च खण्डिताखिलदैत्याय रामायापन्निवारिणे रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः अच्युतानन्त गोविन्द नामोच्चारणभेषजात् नश्यन्ति सकलारोगाः सत्यं सत्यं वदाम्यहम् सत्यं सत्यं पुनः सत्यमुद्धत्य भुजमुच्यते वेदाच्छास्त्रं परमं नास्ति नादेवं केशवात् परम् शरीरे जर्जरीभूते व्याधिग्रस्ते कलेवरे औषध्यं जाह्नवीप्तोऽयं वैद्यो नारायणो आलोड्य सर्वशास्त्राणि विचार्य च पुनः पुनः इदमेकं सुनिष्पन्नं ध्येयो नारायण सदा यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तमा कायेन वाचा मनसेन्द्रियैर्वा बोध्यात्मना वा प्रकृतेः स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि श्रीनारायणायेति समर्पयामि ॐ सर्वं श्रीकृष्णार्पणमस्तु हरिः ॐ।